CIET NCERT द्वारा प्रस्तुतम् अस्ति। षष्ठी कक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। पृष्ठसङ्ख्या 94। अष्टमः पाठः बुद्धिसर्वार्थसाधिका। संसारे उत्तमजीवनाय बुद्धिपूर्वकः व्यवहारः आवश्यकः भवति। बुद्धिपूर्वकेण व्यवहारेण कठिनम् अपि कार्यं सहजं भवति। विशेषतः स्पर्धायाः समये यदि प्रतिपक्षः अतीव प्रबलः तर्हि बुद्धिबलेन वयं तं जेतुं शक्नुमः। शरीरबलात् बुद्धिबलस्य महत्त्वं कथम् अधिकम् इति एषा कथा प्रतिपादयति। एतां कथां वयं पठामः। एकस्मिन् वने एकः नित्यजलपूर्णः महान् सरोवरः अस्ति। कदाचित् एकं पिपासाकुलं गजयूथं वनान्तरात् तत्र आगच्छति। तस्मिन् सरोवरे ते गजाः स्वेच्छया जलं पीत्वा स्नात्वा क्रीडित्वा च सूर्यास्तसमये निर्गच्छन्ति। तस्य च सरोवरस्य तीरे समन्तात् सुकोमलभूमौ बहूनि शशकबिलानि सन्ति, येषु बहवः शशकाः निवसन्ति। गजानां परिभ्रमणेन तेषु बिलेषु निवसन्तः बहवः शशकाः क्षतविक्षताः भवन्ति। केचन पुनः मृताः अपि भवन्ति। अतः शशकाः भीताः चिन्तामग्नाः च भवन्ति। ते दुःखम् अनुभवन्ति। स्वरक्षार्थं च ते उपायं चिन्तयन्ति। इत्थमेव एकं चित्रम् अत्र अस्ति। चित्रे केचन गजाः चलन्ति। शशकाः च भयेन इतस्ततः धावन्ति। पृष्ठसङ्ख्या 95। एकस्मिन् दिने सायङ्काले तेषां शशकानां सभा भवति। सर्वे शशकाः स्वमतं प्रकाशयन्ति, परं ते समाधानं न प्राप्नुवन्ति। अन्ते शशकराजः वदति, अहमेव उपायं चिन्तयामि। अधुना वयं सर्वे स्वगृहं गच्छामः। अन्यस्मिन् दिवसे रात्रौ सः शशकराजः यूथाधिपस्य गजराजस्य समीपं गच्छति। सः गजराजं कथयति, हे गजराज, एषः सरोवरः चन्द्रस्य वासस्थानम् अस्ति। वयं शशकाः तस्य प्रजाः स्मः। अतएव सः शशाङ्कः इति नाम्ना प्रसिद्धः। यदा शशकाः जीवन्ति तदा एव चन्द्रः प्रसन्नः भवति। गजराजः पृच्छति, कथम् अहं विश्वासं करोमि? किं सत्यमेव चन्द्रः सरोवरे तिष्ठति? यदि सरोवरः चन्द्रदेवस्य वासस्थानं तर्हि तत् प्रदर्शयतु। शशकः कथयति, आम्, चन्द्रस्य दर्शनाय आवाम् अधुना एव सरोवरं प्रति चलावः। गजराजः शशकराजेन सह सरोवरस्य समीपं गच्छति। सः जले चन्द्रस्य प्रतिबिम्बं पश्यति, चकितः च भवति। स भयेन चन्द्रं नमति। ततः सः गजयूथेन सह अन्यत्र गच्छति। सः गजयूथः पुनः कदापि तस्य सरोवरस्य समीपं न आगच्छति। शशकाः तत्र सुखेन तिष्ठन्ति। सत्यम् एव उक्तं, बुद्धिः सर्वार्थसाधिका। इयं कथा चित्रमाध्यमेन अपि वर्णिता। चित्रे रात्रिकाले नद्याः तटे शशकराजः गजराजेन सह अस्ति। नद्यौ चन्द्रमसः प्रतिबिम्बम् अपि अस्ति। पृष्ठसङ्ख्या 96। वयं शब्दार्थान् जानीमः। तालिका शब्दः अर्थः हिन्दी इंग्लिश मातृभाषया अर्थं लिखन्तु। सरोवरः जलाशयः, तालाब, पॉन्ड अथवा लेक। गजः हस्ती, हाथी, एलिफेंट, रिक्तस्थानं। शशकः शशः, खरगोश, रैबिट, रिक्तस्थानं। मृताः हताः, मरे हुए, डेड, रिक्तस्थानं। भीताः संत्रस्ताः, डरे हुए, स्केयर्ड, रिक्तस्थानं। प्रतिबिम्बं, छायां, परछाई,
शैडो रिक्तस्थानं, चिन्तामग्नः चिन्ताकुलः चिन्तित वरीड रिक्तस्थानं, शशाङ्कः चन्द्रः चन्द्रमा मून रिक्तस्थानं, नाम्ना नामधेयेन नाम से बाय द नेम रिक्तस्थानं, रिक्तस्थानानि आत्मना पूरयन्तु। अवधेयांशः क्रियापदानां मूलं धातुः अस्ति, यथा पठति इति क्रियापदस्य मूलं पठ इति धातुः अस्ति। निवसन्ति बराबर नि धन वस, भवन्ति बराबर भू कोष्ठक भव, गच्छति बराबर गम कोष्ठकम गच्छ, प्रकाशयन्ति बराबर प्र धन काशी, नमति बराबर नम, तिष्ठन्ति बराबरष्ठा कोष्ठकम तिष्ठ। वयम अभ्यासं कुर्मः। प्रश्न संख्या 1। पाठस्य आधारेण अधोलिखितानां प्रश्नानाम् उत्तराणि एकपदेन लिखन्तु। क सरोवरस्य तीरे सुकोमलभूमौ बिलेषु के निवसन्ति? ख केषां परिभ्रमणेन शशकाः क्षतविक्षताः मृताः च भवन्ति? ग शशकराजः कस्य समीपं गच्छति? घ के स्वमतं प्रकाशयन्ति? ङ कः चन्द्रं नमति? च के सुखेन तिष्ठन्ति? पृष्ठ संख्या 97। प्रश्न संख्या 2। पूर्णवाक्येन उत्तराणि लिखन्तु। क चन्द्रः कदा प्रसन्नः भवति? ख सायङ्काले केषां सभा भवति? ग शशकाः किमर्थम् उपायं चिन्तयन्ति? घ चन्द्रः केन नाम्ना प्रसिद्धः अस्ति? ङ आम् चन्द्रस्य दर्शनाय आवाम् अधुना एव सरोवरं प्रति चलावः इति कः कथयति? प्रश्न संख्या 3। पाठस्य आधारेण पट्टिकातः क्रियापदानि चित्वा वाक्यानि पूरयन्तु। पट्टिका निवसन्ति, चिन्तयन्ति, भवति, कथयति, तिष्ठति। क किं चन्द्रः सरोवरे रिक्तस्थानं? ख सर्वे शशकाः उपायं रिक्तस्थानं। ग सायङ्काले शशकानां सभा रिक्तस्थानं। घ शशकाः सरोवरस्य तीरे रिक्तस्थानं। ङ सः गजराजं रिक्तस्थानं। प्रश्न संख्या 4। उदाहरणानुसारं निम्नलिखितानां पदानां वचनं पुरुषं च लिखन्तु। तालिका पदं पुरुषः वचनं यथा चिन्तयति प्रथम पुरुषः एकवचनं, तिष्ठन्ति जीवन्ति नमति कथयति गच्छति। रिक्तस्थानानि आत्मना पूरयन्तु। तालिका पुरुषः वचनम् आत्मना लिखन्तु। पृष्ठ संख्या 98। प्रश्न संख्या 5। उदाहरणानुसारं समुचितैः क्रियापदैः रिक्तस्थानानि पूरयन्तु। तालिका धातुः एकवचनं, द्विवचनं, बहुवचनं यथा गम गच्छति, गच्छतः, गच्छन्ति। कथ कथयति, रिक्तस्थानं, रिक्तस्थानं। स्था रिक्तस्थानं, रिक्तस्थानं तिष्ठन्ति। क्री करोमि, कुर्वः, रिक्तस्थानं। जीव रिक्तस्थानं, रिक्तस्थानं जीवन्ति। चल रिक्तस्थानं, चलावः, रिक्तस्थानं। रिक्तस्थानानि आत्मना पूरयन्तु। प्रश्न संख्या 6। चित्रस्य आधारेण पञ्चवाक्यानि लिखन्तु। चित्रे एकः वृक्षः अस्ति। वृक्षस्य उपरि बहूनि फलानि सन्ति। वृक्षे एकः वानरः अस्ति। सः अधोभागे फलं क्षिपति। केचन बालकाः तत्र क्रीडन्ति, फलानि एकत्रीकुर्वन्ति। एकः बालकः हस्ते फलं गृह्णाति, बालिका अपि फलानि खादन्ति। क ख ग घ ङ। अत्र
वाक्यानि आत्मना लिखन्तु। पृष्ठ संख्या 99। प्रश्न संख्या 7। अधोलिखितानां पर्यायपदानां मेलनं कृत्वा रिक्तस्थानानि पूरयन्तु। क गजः, ख पदं, ग चन्द्रः, घ सरोवरः, ङ प्रजा। जलाशयः, शशाङ्कः, जनता, चरणः, हस्ती। क भागे गजः इति पदस्य मेलनं हस्ती इति पदेन सह अस्ति। उदाहरणं गजः हस्ती। इत्थमेव सर्वाणि पदानि मेलयन्तु, मेलयित्वा च लिखन्तु। योग्यताविस्तरः। संख्या 1। कार्यारम्भात् कार्यपरिसमाप्तेः कालः वर्तमानकालः उच्यते। 2। वर्तमानकालस्य कृते लट् लकारः भवति। 3। लकारेषु त्रयः पुरुषाः प्रथमः, मध्यमः, उत्तमः एवञ्च त्रीणि वचनानि एकवचनं, द्विवचनं, बहुवचनं भवन्ति। लट् लकारस्य क्रियापदे अधोलिखितानि चिह्नानि भवन्ति। तालिका: पुरुषः एकवचनं, द्विवचनं, बहुवचनं। प्रथमपुरुषः ति तः अन्ति। मध्यमपुरुषः सि थः थ। उत्तमपुरुषः मि वः मः। तालिका: पुरुषः एकवचनं, द्विवचनं, बहुवचनं। प्रथमपुरुषः पठति, पठतः, पठन्ति। मध्यमपुरुषः पठसि, पठथः, पठथ। उत्तमपुरुषः पठामि, पठावः, पठामः। परियोजनाकार्यं: पाठे पठितानां धातुरूपाणां संग्रहणं कुर्वन्तु। तेषां पुरुषं वचनं च लिखन्तु। अष्टमः पाठः समाप्तः। शृण्वन्तः आसन् षष्ठीकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। वाचनस्वरः डॉक्टर चञ्चलकुमारी। ध्वन्याङ्कनं मञ्जुकुमारी। निर्माणसहयोगः कुसुमलता। निर्देशनम् एवं निर्माणं विमलेश चौधरी। एवञ्च प्रस्तुतिः CIET NCERT नवदेहली भारतम्।